जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्रीरामचन्द्र परब्रह्मणे नमः। सर्गः 61 श्लोका नंबर 1। अथ एकषष्टितमः सर्गः। ततो जाम्बवतो वाक्यमगृह्णन्तवनौकसः अंगदप्रमुखा वीरा हनूमांश्च महाकपिः। प्रीतिमन्तस्ततः सर्वे वायुपुत्रपुरःसराः महेन्द्राग्रात् समुत्पत्य कुप्लुवुः प्लवगर्षभाः। मेरुमन्दरसङ्काशा मत्ता इव महागजाः छादयन्त इवाकाशं महाकाया महाबलाः। सभाज्यमानं भूतैस्तमात्मवन्तं महाबलं हनूमन्तं महावेगं वहन्त इव दृष्टिभिः। राघवे चार्थनिर्वृत्तिं कर्तुं च परमं यशः समाधाय समृद्धार्थाः कर्मसिद्धिभिरुन्नताः। प्रियाख्यानोन्मुखाः सर्वे सर्वे युद्धाभिनन्दिनः सर्वे रामप्रतीकारे निश्चितार्था मनस्विनः। प्लवमानः खमाप्लुत्य ततस्ते काननौकसः नन्दनोपममासेदुर्वनं द्रुमशतायुतम् यत्तन्मधुवनं नाम सुग्रीवस्याभिरक्षितम् अदृश्यं सर्वभूतानां सर्वभूतमनोहरम्। यद्रक्षति महावीरः सदा दधिमुखः कपिः मातुलः कपिमुख्यस्य सुग्रीवस्य महात्मनः। ते तद्वनमुपागम्य बभूवुः परमोत्कटाः वानरा वानरेन्द्रस्य मनः कान्तं महावनम्। ततस्ते वानरा हृष्टा दृष्ट्वा मधुवनं महत् कुमारमभ्ययाचन्त मधूनि मधुपिङ्गलाः। ततः कुमारस्तान् वृद्धान् जाम्बवत् प्रमुखान् कपीन् अनुमान्य ददौ तेषां निसर्गं मधुभक्षणे। तेन सृष्टाः कुमारेण धीमता वालिसूनुना हरयः समपद्यन्त द्रुमान् मधुकराकुलान् भक्षयन्तः सुगन्धीनि मूलानि च फलानि च। जग्मुः प्रहर्षं ते सर्वे बभूवुश्च मदोत्कटाः। ततश्चानुमताः सर्वे सुसंहृष्टा वनौकसः मुदिताश्च ततस्ते च प्रनृत्यन्ति ततस्ततः। गायन्ति केचित् प्रहसन्ति केचित् नृत्यन्ति केचित् प्रणमन्ति केचित् पतन्ति केचित् प्रचरन्ति केचित् प्लवन्ति केचित् प्रलपन्ति केचित् परस्परं केचिदुपाश्रयन्ति परस्परं केचिदधिब्रुवन्ति द्रुमाद्रुमं केचिदभिद्रवन्ति क्षितौ नगाग्रान्निपतन्ति केचित् महीतलात् केचिदुदीर्णवेगाः महाद्रुमाग्राण्यभिसम्पतन्ति गायन्तमन्यः प्रहसन्नुपैति हसन्तमन्यः प्ररुदन्नुपैति रुदन्तमन्यः प्रणदन्नुपैति। समाकुलं तत्कपिसैन्यमासीत् न चात्र कश्चिन्न बभूव मत्तः न चात्र कश्चिन्न बभूव दृप्तः। ततो वनं तत्परिभक्ष्यमाणं द्रुमांश्च विध्वंसितपत्रपुष्पान् समीक्ष्य कोपाद्दधिवक्त्र
सहस्रनामा निवारयामास कपिः कपिंस्तान् सतः प्रवृद्धैः परिभत्स्यमानः वनस्य गोप्ता हरिवृद्धवीरः चकार भूयो मतिमुग्रतेजाः वनस्य रक्षां प्रति वानरेभ्यः उवाच कांश्चित् परुषाण्यभीतम् असक्तमन्यांश्च तलैर्जघान समेत्य कैश्चित् कलहं चकार तथैव साम्नोपजगाम कांश्चित् सतैर्मदादप्रतिवार्य वेगैः बलाच्च तेन प्रतिवार्यमाणैः प्रदर्शने त्यक्तभयैः समेत्य प्रकृष्यते चाप्यनवेक्ष्य दोषम् नखैस्तुदन्तो दशनैर्दशन्तः तलैश्च पादैश्च समापयन्तः मदात् कपिं ते कपयः समन्तात् महावनं निर्विषयं च चक्रुः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 61तमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।